अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसूं शिखायै वषट् हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वंषट् हंसः अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् गमागमस्तं गगनादिशून्यम् चिद्रूपदीपं तिमिरापहारम् पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपम् देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यम् सोऽहं भावेन पूजयेत् हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंसेति यो ब्रूयात् हंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभे।